अथैकचत्वारिंशः सर्गः। अथ तस्मिन्निमित्तानि दृष्ट्वा लक्ष्मणपूर्वजः सुग्रीवम् सम्परिष्वज्य रामो वचनमब्रवीत्। असम्मन्त्र्य मया सार्धम् तदिदम् साहसम् कृतम्। एवम् साहसयुक्तानि न कुर्वन्ति जनेश्वराः। संशये स्थाप्य माम् चेदम् बलम् चेमम् विभीषणम्। कष्टम् कृतमिदम् वीरसाहसम् साहसप्रिया। इदानीम् मा कृथा वीर एवम् विधमरिन्दमा। त्वयि किञ्चित् समापन्ने किम् कार्यम् सीतया मम। भरतेन महाबाहो लक्ष्मणेन यवीयसा। शत्रुघ्नेन च शत्रुघ्नः स्वशरीरेण वा पुनः। त्वयि चानागते पूर्वमिति मे निश्चिता मतिः। जानतश्चापि ते वीर्यम् महेन्द्रवरुणोपमा। हत्वाहम् रावणम् युद्धे सपुत्रबलवाहनम्। अभिषिच्य च लङ्कायाम् विभीषणमथापि च। भरते राज्यमारोप्य त्यक्ष्ये देहम् महाबल। तमेवम् वादिनम् रामम् सुग्रीवः प्रत्यभाषत। तव भार्यापहर्तारम् दृष्ट्वा राघव रावणम्। मर्शयामि कथम् वीरजानन् विक्रममात्मनः। इत्येवम् वादिनम् वीरमभिनन्द्य च राघवः। लक्ष्मणम् लक्ष्मिसम्पन्नमिदम् वचनमब्रवीत्। परिगृह्योदकम् शीतम् वनानि फलवन्ति च। बलौघम् संविभज्येमम् व्यूह्य तिष्ठाम लक्ष्मण। लोकक्षयकरम् भीमम् भयम् पश्याम्युपस्थितम्। निबर्हणम् प्रवीराणाम् वृक्षवानररक्षसा। वाता हि परुषम् वान्ति कम्पते च वसुन्धरा। पर्वताग्राणि वेपन्ते नदन्ति धरणीधराः। मेघाक्रव्यादसङ्काशाः परुषाः परुषस्वराः। क्रूराः क्रूरम् प्रवर्षन्ते मिश्रम् शोणितबिन्दुभिः। रक्तचन्दनसङ्काशा सन्ध्या परमदारुणा। ज्वलच्च निपतत्येतदादित्यादग्निमण्डलम्। आदित्यमभिभाष्यन्ति जनयन्तो महद्भयम्। दीनादीनस्वरा घोरा अप्रशस्ता मृगद्विजाः। रजन्यामप्रकाशश्च सन्तापयति चन्द्रमाः। कृष्णरक्तांशुपर्यन्तो यथा लोकस्य संक्षये। ह्रस्वो रूक्षोऽप्रशस्तश्च परिवेशः सुलोहितः। आदित्यमण्डले नीलम् लक्ष्मलक्ष्मण दृश्यते। दृश्यन्ते न यथावच्च नक्षत्राण्यभिवर्तते। युगान्तमिव लोकस्य पश्य लक्ष्मण शंसति। काकाश्येनास्तथा गृध्रा नीचैः परिपतन्ति च। शिवाश्चाप्यशुभावाचः प्रवदन्ति महास्वनाः। शैलैः शूलैश्च खड्गैश्च विमुक्तैः कपिराक्षसैः। भविष्यत्यावृता भूमिर्मांसशोणितकर्दमा। क्षिप्रमद्य दुराधर्षाम् पुरीम् रावणपालिताम्। अभियामजवेनैव सर्वतो हरिभिर्वृताः। इत्येवम् तु वदन् वीरो लक्ष्मणम् लक्ष्मणाग्रजः। तस्मादवातरच्छीघ्रम् पर्वताग्रान्महाबलः। अवतीर्य तु धर्मात्मा तस्माच्छैलात् स राघवः। परैः परमदुर्धर्षम् ददर्श बलमात्मनः। सन्नह्य तु स सुग्रीवः कपिराजबलम् महत्। कालज्ञो राघवः काले संयुगायाभ्यचोदयत्। ततः काले महाबाहुर्बलेन महतावृतः। प्रस्थितः पुरतो धन्वी लङ्कामभिमुखः पुरीम्। तम् विभीषण सुग्रीवो हनूमाञ्जाम्बवान्नलः। वृक्षराजस्तथा नीलो लक्ष्मणश्चान्वयुस्तदा। ततः पश्चात्सु महती पृतनर्क्षवनौकसा। प्रच्छाद्य महतीम् भूमिमनुयाति स्म राघवम्। शैलशृङ्गानि शतशः प्रवृद्धांश्च महीरुहान्। जगृहुः कुञ्जरप्रख्या वानराः परवारणाः। तौ त्वदीर्घेण कालेन भ्रातरौ रामलक्ष्मणौ। रावणस्य पुरीम् लङ्कामासेदतुररिन्दमौ। पताकामालिनीम् रम्यामुद्यानवनशोभिताम्। चित्रवप्राम् सुदुष्प्रापामुच्चैः प्राकारतोरणाम्।
ताम् सुरैरपि दुर्धर्षाम् रामवाक्यप्रचोदिताः यथा निदेशम् सम्पीड्यन्यविशन्तवनौकसः लङ्कायास्तूत्तरद्वारम् शैलशृङ्गमिवोन्नतम् रामः सहानुजोधन्वी जुगोपचरुरोध च लङ्कामुपनिविष्टस्तु रामो दशरथात्मजः लक्ष्मणानुचरो वीरः पुरीम् रावणपालिताम् उत्तरद्वारमासाद्य यत्र तिष्ठति रावणः नान्यो रामाद्धितद्वारम् समर्थः परिरक्षितुम् रावणाधिष्ठितम् भीमम् वरुणेनेव सागरम् सायुधैराक्षसैर्भीमैरभिगुप्तम् समम् ततः लघूनाम् त्रासजननम् पातालमिव दानवैः विन्यस्तानि च योधानाम् बहूनि विविधानि च ददर्शायुधजालानि तथैव कवचानि च पूर्वम् त्वद्वारमासाद्य नीलो हरिचमूपतिः अतिष्ठत्सह मैन्देन द्विविधेन च वीर्यवान् अङ्गदो दक्षिणद्वारम् जग्राहसु महाबलः ऋषभेण गवाक्षेण गजेन गवयेन च हनूमान् पश्चिमद्वारम् ररक्ष बलवान् कपिः प्रमाथिप्रघसाभ्याम् च वीरैरन्यैश्च सङ्गतः मध्यमे च स्वयम् गुल्मे सुग्रीवः समतिष्ठत सह सर्वैर्हरिश्रेष्ठैः सुपर्णपवनोपमैः वानराणाम् तु 36 कोट्यः प्रख्यातयूथपाः निपीड्योपनिविष्टाश्च सुग्रीवो यत्र वानरः शासनेन तु रामस्य लक्ष्मणः स विभीषणः द्वारे द्वारे हरीणाम् तु कोटिम् कोटीर्न्यवेशयत् पश्चिमेन तु रामस्य सुषेणः सह जाम्बवान् अदूरान्मध्यमे गुल्मे तस्थौ बहुबलानुगः ते तु वानरशार्दूलाः शार्दूला इव दंष्ट्रिणः गृहीत्वा द्रुमशैलाग्रान् हृष्टा युद्धाय तस्थिरे सर्वे विकृतलाङ्गूलाः सर्वे दंष्ट्रानखायुधाः सर्वे विकृतचित्राङ्गाः सर्वे च विकृताननाः दशनागबलाः केचित् दशगुणोत्तराः केचिन्नागसहस्रस्य बभूवुस्तुल्यविक्रमाः सन्ति चौघबलाः केचित् शतगुणोत्तराः अप्रमेयबलाश्चान्ये तत्रासन्हरियूथपाः अद्भुतश्च विचित्रश्च तेषामासीत् समागमः तत्र वानरसैन्यानाम् शलभानामिवोद्गमः परिपूर्णमिवाकाशम् सम्पूर्णेव च मेदिनी लङ्कामुपनिविष्टैश्च सम्पतद्भिश्च वानरैः शतसहस्राणाम् पृतनर्क्षवनौकसाम् लङ्काद्वाराण्युपाजग्मुरन्ये योद्धुम् समन्ततः आवृतः स गिरिः सर्वैस्तैः समन्तात् प्लवङ्गमैः अयुतानाम् सहस्रम् च पुरीम् तामभ्यवर्तत वानरैर्बलवद्भिश्च बभूवद्रुमपाणिभिः सर्वतः संवृता लङ्का दुष्प्रवेशापि वायुना राक्षसा विस्मयम् जग्मुः सहसाभिनिपीडिताः वानरैर्मेघसङ्काशैः शक्रतुल्यपराक्रमैः महान् शब्दोऽभवत्तत्र बलौघस्याभिवर्ततः सागरस्येव भिन्नस्य यथा स्यात् सलिलस्वनः तेन शब्देन महता सप्राकारा सतोरणा लङ्का प्रचलिता सर्वा सशैलवनकानना रामलक्ष्मणगुप्ता सा सुग्रीवेण च वाहिनी बभूव दुर्धर्षतरा सर्वैरपि सुरासुरैः राघवः सन्निवेश्यैवम् स्वसैन्यम् रक्षसाम् वधे सम्मन्त्र्य मन्त्रिभिः सार्धम् निश्चित्य च पुनः पुनः आनन्तर्यमभिप्रेप्सुः क्रमयोगार्थतत्त्ववित् विभीषणस्यानुमते राजधर्ममनुस्मरन् अङ्गदम् वालितनयम् समाहूयेदमब्रवीत् गत्वा सौम्य दशग्रीवम् ब्रूहि मद्वचनात् कपे लङ्घयित्वा पुरीम् लङ्काम् भयम् त्यक्त्वा गतव्यथः भ्रष्टश्रीकम् गतैश्वर्यम् मुमूर्षा नष्टचेतनम् ऋषीणाम् देवतानाम् च गन्धर्वाप्सरसाम् तथा
नागानामथ यक्षाणाम् राज्ञाम् चरजनीचर यच्च पापम् कृतम् मोहादवलिप्तेन राक्षसा नूनम् ते विगतो दर्पः स्वयम् भूवरदानजः तस्य पापस्य सम्प्राप्ता व्युष्टिरद्य दुरासदा यस्य दण्डधरस्तेऽहम् दाराहरणकर्षितः दण्डम् धारयमाणस्तु लङ्काद्वारे व्यवस्थितः पदवीम् देवतानाम् च महर्षीणाम् च राक्षसा राजर्षीणाम् च सर्वेषाम् गमिष्यसि युधि स्थिरः बलेन येन वै सीताम् मायया राक्षसाधमा मामतिक्रमयित्वा त्वम् हृतवांस्तन्निदर्शय अराक्षसमिमम् लोकम् कर्तास्मि निशितैः शरैः न चेच्छरणमभ्येषितामादाय तु मैथिलीम् धर्मात्मा राक्षसश्रेष्ठः सम्प्राप्तोऽयम् विभीषणः लङ्कैश्वर्यमिदम् श्रीमान् ध्रुवम् प्राप्नोत्यकण्टकम् न हि राज्यमधर्मेण भोक्तुम् क्षणमपि त्वया शक्यम् मूर्खसहायेन पापेनाविदितात्मना युध्यस्व माधृतिम् कृत्वा शौर्यमालम्ब्य राक्षसा मच्छरैस्त्वम् रणेषाम् तस्ततः पूतो भविष्यसि यद्याविशसि लोकाम् स्त्रीन् पक्षीभूतो निशाचर मम चक्षुः पथम् प्राप्य न जीवन् प्रतियास्यसि ब्रवीमि त्वाम् हितम् वाक्यम् क्रियतामौर्ध्वदैहिकम् सुदृष्टा क्रियताम् लङ्का जीवितम् ते मयि स्थितम् इत्युक्तः स तु तारेयो रामेणाक्लिष्टकर्मणा जगामाकाशमाविश्य मूर्तिमानिव हव्यवाट् सोऽतिपत्यमुहूर्तेन श्रीमान् रावणमन्दिरम् ददर्शासीनमव्यग्रम् रावणम् सचिवैः सह ततस्तस्या विदूरेण निपत्य हरिपुङ्गवः दीप्ताग्निसदृशस्तस्थावङ्गदः कनकाङ्गदः तद्रामवचनम् सर्वमन्यूनाधिकमुत्तमम् सामात्यम् श्रावयामास निवेद्यात्मानमात्मना दूतोऽहम् कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः वालिपुत्रोऽङ्गदो नाम यदि ते श्रोत्रमागतः आहत्वाम् राघवो रामः कौसल्यानन्दवर्धनः निष्पत्यप्रतियुध्यस्व नृशंस पुरुषो भव हन्तास्मि त्वाम् सहामात्यम् सपुत्रज्ञातिबान्धवम् निरुद्विग्नास्त्रयो लोका भविष्यन्ति हते त्वयि देवदानवयक्षाणाम् गन्धर्वोरगरक्षसाम् शत्रुमद्योद्धरिष्यामि त्वामृषीणाम् च कण्टकम् विभीषणस्य चैश्वर्यम् भविष्यति हते त्वयि न चेत्सत्कृत्य वैदेहीम् प्रणिपत्य प्रदास्यति इत्येवम् परुषम् वाक्यम् ब्रुवाणे हरिपुङ्गवे अमर्षवशमापन्नो निशाचरगणेश्वरः ततः सरोषमापन्नः शशास सचिवांस्तदा गृह्यतामिति दुर्मेधा वध्यतामिति चासकृत् रावणस्य वचः श्रुत्वा दीप्ताग्निमिव तेजसा जगृहुस्तम् ततो घोराश्चत्वारो रजनीचराः ग्राहयामास तारेयः स्वयमात्मानमात्मवान् बलम् दर्शयितुम् वीरो यातु धानगणे तदा सतान् बाहुद्वयासक्तानादाय पतगानिव प्रासादम् शैलसङ्काशमुत्पपाताङ्गदस्तदा तस्योत्पतनवेगेन निर्धूतास्तत्र राक्षसाः भूमौ निपतिताः सर्वे राक्षसेन्द्रस्य पश्यतः ततः प्रासादशिखरम् शैलशृङ्गमिवोन्नतम् चक्राम राक्षसेन्द्रस्य वालिपुत्रः प्रतापवान् पफाल च तदाक्रान्तम् दशग्रीवस्य पश्यतः पुरा हिमवतः शृङ्गम् वज्रेणेव विदारितम् भङ्क्त्वा प्रासादशिखरम् नाम विश्राव्य चात्मनः विनद्यसु महानादमुत्पपात विहायसा व्यथयन् राक्षसान् सर्वान् हर्षयंश्चापि वानरान् स वानराणाम् मध्ये तु रामपार्श्वमुपागतः रावणस्तु परम् चक्रे क्रोधम् प्रासादधर्षणात् विनाशम् चात्मनः पश्यन् निःश्वासपरमोऽभवत्
रामस्तु बहुभिर्हृष्टैर्विनदद्भिः प्लवङ्गमैः वृतो रिपुवधाकाङ्क्षी युद्धायैवाभ्यवर्तत सुषेणस्तु महावीर्यो गिरिकूटोपमो हरिः बहुभिः संवृतस्तत्र वानरैः कामरूपिभिः स तु द्वाराणि संयम्य सुग्रीववचनात् कपिः पर्यक्रामत दुर्धर्षो नक्षत्राणीव चन्द्रमाः तेषामक्षौहिणिशतम् समवेक्ष्य वनौकसा लङ्कामुपनिविष्टानाम् सागरम् चाभिवर्तत राक्षसा विस्मयम् जग्मुस्त्रासम् जग्मुस्तथा परे अपरे समरे हर्षाद्धर्षमेवोपपेदिरे कृत्स्नम् हि कपिभिर्व्याप्तम् प्राकारपरिखान्तरम् ददृशो राक्षसादीनाः प्राकारम् वानरीकृतम् हाहाकारमकुर्वन्त राक्षसा भयमागताः तस्मिन्महाभीषणके प्रवृत्ते कोलाहले राक्षसराजयोधाः प्रगृह्य रक्षांसि महायुधानि युगान्तवाता इव संविचेरुः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 41 सर्गः।